श्रीकाञ्चिकामकोटिपीठाधिपतिजगद्गुरु श्रीजयेन्द्रसरस्वती श्रीपादानाम् नमः नमःपूर्विका पुष्पाञ्जलिः ॐ जयाख्यया सरस्वत्यै नमो नमः ॐ तमोपहग्रामरत्नसम्भूताय नमो नमः ॐ महादेव महादेवमहीदेव तनूजाय नमो नमः ॐ सरस्वती गर्भशुक्ति सरस्वतीगर्भशुक्तिमुक्तारत्नाय ते नमः ॐ ओम् कौमाराय नमो नमः ॐ मध्यार्जुन गजारण्य मध्यार्जुनगजारण्याधीतवेदाय ते नमः ॐ स्ववृत्तप्रीणिताशेषध्यापकाय नमो नमः ॐ तपोनिष्ठगुरज्ञात वैभवाय नमो नमः ॐ गीर्वाज्ञापादनरत पितृदत्तायते नमः ॐ जयाब्दे स्वीकृततुरीयाश्रमाय नमो नमः ॐ जयाख्यया स्वगुरुणा दीक्षिताय नमो नमः ॐ ब्रह्मचर्यादेवलब्ध नमो नमः ॐ सर्वतीर्थतटे लब्ध नमः षाय वासः शरीराय नमो नमः ॐ वाक्यज्ञाचार्योपदिष्टमहावाक्याय ते नमः ॐ नित्यं नित्यङ्गुरुपदद्वन्द्वनतिशीलाय ते नमः ॐ लीलया वामहस्ताग्रधृतदण्डाय ते नमः ओं बिल्वादी बिलवादी मलाधर्त नमो नमः नम तुलसी माला भूषिताय नमो नमः ओम कामकोटी महापीठाधीशराय नमो नमः सुवृत्त ओं निवासाय नमो नमः पादानत जनक्षेम साधकाय नमो नम ओं ज्ञानदानोत्कमधुरषणा नमो नम ओं गुरप्रिया ब्रह्मसूत्र वृत्तिकर्त्रे नमो नम ओं जगद्गुवरिष्ठा महते महसे ओम भारतीय सदाचार परित्रात्रे नमो नम ओं मर्यादोलघ्य जनता सुदूराय नमो भावाप्त य नमो नमः ॐ भावकाय नमो नमः ॐ शिकामकोटिपीठाग्र्यनिकेताय नमो नमः ॐ करणाय नमो नमः ओम् चन्द्रशेखरचित्ताब्जाह्लादकाय नमो नमः ॐ पूरितस्वगुरुत्तम् सङ्कल्पाय नमो नमः त्रिवार ओं त्रिवारचंद्रमौलश पूजकाय नमो नम ओं ध्यान ध्यानसलीन मानसाय नमो नम ओं स्वर्णरथ बाहितांबाए ते नम ओं परिष्कृताखिलांडेशी ताटकाय नमो नम ओं रत्नभूषित नृत्येश हस्तपादा नम ॐ वेङ्कटाद्रीशकरुणाप्लाविताय नमो नमः ॐ काश्यांशिकामकुटीश आलयकर्त्रे नमो नमः ॐ कामाक्ष्याम्वालयस्वर्णच्छादकाय नमो नमः ॐ कुम्भाभिषेकसन्दीप्तालयव्राताय ते नमः ॐ कालट्याम् शङ्कर्यस्य स्तम्भकर्त्रे नमो नमः ओम् राजराजाख्यचोलस्य स्वर्णमौलिकृते नमः ओम् गोशालानिर्मितिकृतगोरक्षाय नमो नमः ॐ तीर्थेषु भगवत्पादस्मृत्यालयकृते नमः ॐ निर्वहित्रे नमो नमः ॐ दीक्षिताय नमो नमः ॐ देहल्यां स्कन्दगिर्याख्यालयकर्त्रे नमो नमः ॐ पोषकाय नमो नमः ओम् रुचिदाय नमो नमः ॐ युक्त्या दर्शयित्रे नमो नमः ओम् स्वभ्यस्तनियमोन्नीत ध्यानयोगायते नमः ओम परधाम पराकाश नमः ओम ते नम ओं शोभायते नमः नम ओं शिषडुणयत स्वचित्ताय नमो नम ओं जनता रक्षकाय नमो नम ओं स्वशरीर हेम भासे नमो नम ओम् अग्नितप्तः सर्णपट्यतुल्यफालाय ते नमः ओम् विभूतिविलसच्छुभ्रललाटाय नमो नमः ओम् परिव्रार्गणसंसेव्य पदाब्जाय नमो नमः ओम् आर्तातिश्रवणापोह रथचित्ताय ते नमः ग्रामीणजनतावृत्तिकल्पकाय नमो नमः ॐ जनकल्याणरचनाचतुराय नमो नमः ओम् जनजागरणासक्तिदायकाय नमो नमः ओम् शङ्करोपज्ञसुपथ सञ्चाराय नमो नमः ओम् अद्वैतशास्त्ररक्षायाम् सुलग्नाय नमो नमः ओम् योजकाय नमो नमः ओम् धुरीणाय नमो नमः ॐ भगवत्पूज्यपादानामपराकृतये नमः ं स्वयात्रूत भारो नम ओं नेूपमहित पदाजा नमो नम ओं चिंतितक्षिण सपूर्ण सकला नमो नम ओं यथकर्मकृद्वर्गोत्साहय नमो नम ओम मधुरा भाषण प्रीत स्वाश्रिताय नमो नम ओम, ओम सर्वदा शिवमस्वीत्याशंसकाय नमो नम ॐ चित्रीयमाणजनतासन्दिष्टाय नमो नमः ॐ शरणागतदीनात् परित्रात्रे नमो नमः ॐ सौभाग्यजनकापाङ्गवीक्षणाय नमो नमः ॐ दुरवस्थितहृत्ताप शामकाय नमो नमः ॐ दुर्योज्य विमतव्रात समन्वयकृते नमः ॐ निरस्तालस्य मोहाशा विक्षेपाय नमो नमः ॐ अनुगन्तृदरासाद्य पदवेगायते नमः ॐ ओम् विचित्राय नमो नमः ॐ सदा शुचे नमः ओम् नवषष्टितमाचार्य शङ्कराय नमो नमः ॐ विविधार्तजनप्रार्थ्य स्वगृहागतये नमः ॐ ओम् जैत्रयात्राव्याजकृष्टजनस्वान्तायते नमः ॐ वसिष्ठधौम्यसदृशदेशिकाय नमो नमः ओम् असकृत्क्षेत्रतीर्थादियात्रातृप्ताय ते नमः ॐ श्रीचन्द्रशेखरगुरोः एकशिष्याय ते नमः ॐ ओम् क्रियान्वयकृते नमः ॐ गुरुवर्यकृपालब्धसमभावायते नमः मौलीश पूजकाय नमो नम ओं जन आश्रयद नमो नम अवृत्तिको आवृत्तिकोपदृत्ता वृत्तिदाय नमो नम ओं सगुरूपजा विश्वव्याल नम ओं विश्वराष्ट्रीय कृते नम ओम विद्यालेश विद्या सद्धर्म बोधदात्रे नमो नम ॐ देवालयेश्वरचकादिवृत्तिदात्रे नमो नमः ॐ कैलासे मूर्तिस्थापकते नमः ॐ कैलासमानससरो यात्रापूतहृदे नमः ॐ असमे बालसप्ताद्रिनाथालयकृते नमः ॐ शिष्टवेदाध्यापकानां मानयित्रे नमो नमः ॐ महारुद्रातिरुद्रादितोषितेशायते नमः ओम् असुगुच्छतचण्डीभिः अर्हिताम्बायते नमः ओम् ख्याप ख्यापयित्रे नमो नमः ओम् शिष्टशङ्करविजयस्वर्च्यमानपदे नमः ॐ परित्यज्य मौनम् वटाधस्थितिम् च प्रदेशात प्रदेशं प्रदेशात्प्रदेशम् जनान् धर्ममार्गे नयञ्चि जयेंद्रो गुरुर्भाति चित्ते ॐ गुरुभ्यो नमः हरिः ओम्